Vyasya Shri Aditya Hridaya Stotra Mahamantrasya Agastyo Bhagavan Rishihi Anushtup Chandaha Shri Adiyatma Surya Narayano Devata Nirasta Sesha Vighnataya Brahma Vidyadi Siddhyarthe Sarvatra Jaya Siddhyarthe Jape Vini Yoga Dhyanam Jayatu Jayatu Suryam Saptalokaika Deepam Kirana Samita Papa Klesha Dukhasya Nasham Aruna Kirana Gamyam Adim Aditya Murtim Sakala Bhuvana Vandyam Bhaskaram Tam Namami Tato Yuddha Parishrantam Samare Chintaya Sthitam Ravanam Chagrato Drishtva Yuddhaya Samupasthitam Daivatrishya Samagamya Drashtum Abhyagato Ranam Upagamya Bravidramam Agastyo Bhagavan Rishihi Mahabaho Shrunu Guhyam Sanatanam Yena Sarvanarin Vatsa Samare Vijayishyasi Aditya Hridayam Punyam Sarvashatru Vinashanam Jayamaham Jape Nityam Akshayam Paramam Shivam Sarva Mangala Mangalyam Sarva Papa Pranashanam Chinta Shoka Prashamanam Ayurvardhanam Uttamam Rashmimantam Samudyantam Devasura Namaskritam Pujayashva Vivashvantam Bhaskaram Bhuvaneshwaram Sarva Devatma Koheshah Tejasvi Rashmi Bhavanah Yesha Devasura Gana Loka Patida Bhasti Bihi Yesha Brahma Cha Vishnuscha Sivaskanda Prajapatihi Mahendro Dhanadakkalo Yamasso Mohya Pampatihi Pitaro Vasavasadhya Yashvinau Maruto Manuhu Vayurvakni praja pranah Rutukarta prabhakarah Aditya Samita Suryah Khagapushag bhastiman Suvarna sadrusho bhanur Hiranyareta divakarah Haridashvasahasrachihi Sapta Saptir Marichiman Dimiron Mathana Shambhus Dvashta Martandam Shuman Hiranya Garbhashishirastapano Bhaskaror Vihi Agni Garbhodite Kutrah Shankha Shishira Nashanah Yo
मनाथस्तमो भेदि ऋग्यजुस्सामपारगः घनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये निनाधिपतये नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नम पद्मप्रमोदाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः समोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय ऋचये लोकसाक्षिणे नाशयत्येष वैभूतम् सदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष चैवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनाम् फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवम् जगत्पतिम् एतत्त्रिगुणितम् जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणम् त्वम् वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथा गतम् एतच्छ्रुत्वा महातेज नष्टशोको भवत् तदा धारयामास सुप्रीतो राघव प्रयतात्मवान्
नित्यम् प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान् कराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणम् प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महतावधे तस्य धृतोऽभवत् अथ रविरवदन्निरीक्ष्य रामम् मुदितमनः परमम् प्रहृष्यमाणः निशिचरपति संक्षयम् विदित्वा सुरगणमद्य गतो वचस्त्वरेति भानो भास्करमार्ताण्ड चण्डरश्मे दिवाकर आयुरारोग्यमैश्वर्यम् श्रियम् पुत्रम् च देहि मे